सुस्वागतम मम ईश्वर की ओर चैनल नामनी छवि सम्मिलिते वार्ता प्रवाहे नमामि सर्वजना ईश्वरोन्मुखा मुमुक्षा संतजना साधकजना भक्तजना च। प्रार्थना। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरुवे नमः। ध्यान मूले गुरुर्मूर्ति पूजा मूले गुरुपदम मंत्र मूले गुरुर्वाक्यम मोक्ष मूले गुरु कृपा। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। अहमद्य मानव जीवनस्य उद्देश्य विषये वार्ता कर्तुम् इच्छामि। सनातन धर्मस्य धार्मिक ग्रंथे मानवस्य जीवनोद्देश्य विषये इदं श्लोकम् उच्यते। धर्मार्थ काम मोक्षाणां पुरुषार्थः चतुर्विधम्। उपरोक्त श्लोके मानवस्य चतुर्लक्ष्यस्य वर्णनम् अस्ति। अंतिम लक्ष्यं मोक्षं प्रधानम् उच्यते। अहमद्य प्रमुखतया मोक्ष विषयस्य विवेचनं करोमि। मोक्षं किम् आवश्यकं मनुष्याणाम् इति प्रश्नम्। तस्योत्तरं जन्म मरण चक्रात् समाप्त्यर्थं मोक्षम् आवश्यकम्। मानवः सृष्टि आदिकालात् विविधयोनिं भ्रमति। उदाहरणं मनुष्ययोनि, पशुयोनि, खगयोनि, वृक्षयोनि, जलचरा, नभचरा च। जन्मं धारयति, जन्म मृत्यु चक्रं भ्रमति, विविध प्रकारेण दुःखम् अनुभवति। इदं दुःख प्रकारम् आदि व्याधि शोकं कष्टं पीडां जन्म दुःखं मृत्यु दुःखम् अनुभवति इति दारुण कष्टं प्राप्नोति। उपरोक्त दुःखस्य निवारणार्थं जन्म मृत्यु चक्रात् मुक्त्यर्थं मोक्षम् आवश्यकम्। मोक्ष प्राप्त्यर्थं ईश्वरानुभूतिं आत्मानुभूतिं स्वात्मबोधम आत्मानुसंधानम् आवश्यकम्। उपरोक्त उद्देश्यस्य पूर्तिं ध्यान साधना आवश्यकम्। अन्य उपायं नास्ति। सर्वे जानन्ति सर्वविदिताः शरीरम् ईश्वरस्य मन्दिरम् आत्मानं गृहं शरीरम्। अस्मिन् शरीरे अंगुष्ठमात्र प्रदेशे निवसति आत्मा। अविनाशी आत्मा परमात्मानम् अंशः रामचरितमानसे तुलसीदासः कथयति। ईश्वर अंश जीव अविनाशी। अविनाशी जीवात्मा परमात्मानम् अंशः। अन्य चर्चायां रामचरितमानसे तुलसीदासः कथयति। भवानी शंकरौ वंदे श्रद्धा विश्वासरूपिणौ ताभ्यां विना न पश्यन्ति स्वान्तः स्थित ईश्वराः। उपरोक्त श्लोकानुसारेण इदं स्पष्टं यत् ईश्वरः अस्मिन् शरीरे निवसति। शरीरः ईश्वरस्य मन्दिरम् आत्मरूपेण आवासम्। अतः शरीरं मन्दिरः ईश्वरालयः शरीरम्। वयं सर्वे जनाः ईश्वरम् अस्मिन् भौतिक संसारे बहिर्मुखं भूत्वा मन्दिरे तीर्थे समुद्रे आकाशे पर्वते भ्रमन्ति। तस्य प्रमाणे निम्नवाक्ये पश्यन्तु। कस्तूरी कुंडलिवस मृग ढूंढे बनमाहि ऐसे घटघटी राम है दुनिया देखे न। उपरोक्त वाक्ये स्पष्टं बोधयति यत् ईश्वरः सर्वव्यापकः घटाकाशः ब्रह्माण्डे सर्वस्थाने उपस्थितम् अस्ति। तस्य प्रमाणम् इदम् ईशावास्य उपनिषदस्य मंत्रम् ईशावास्य इदं सर्वं यत् किंचित् जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मा गृधः कस्यचित् धनम्। तस्य प्रमाणम् ईशावास्यस्य इदं मंत्रं सिद्ध्यति। उपरोक्त मंत्रानुसारेण इदं संसारे सर्वत्र ईश्वरस्य प्रभावेण प्रभावितः नियंत्रितः ईश्वरः अस्य ब्रह्माण्डस्य जनकः पालकः संहारकर्ता च। तस्य ईश्वरस्य
प्राप्त्यर्थम योगिनां निर्दिष्टं योगमार्गं सुगम्यं ऋषीणां योगिनां कथनानुसारेण ध्यान अवस्थायां हृदय स्थिते देशे परमात्मा दर्शनं संभवम् आत्मानुभूतिम् ईश्वरानुभूतिं संभवं द्वितीय मार्गं न अस्ति। मानवस्य प्रथमधर्मम् आत्मानुसन्धानम् अन्यथा पुनरपि जन्मं पुनरपि मरणम् इति संभवम्। अन्य श्लोके कथयति ऋषयः शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरणं सर्वलोकैकनाथम्। उपरोक्त श्लोके स्पष्टं यत् समस्त देवाः योगिनः ऋषयः ध्यानावस्थायां भूत्वा स्वहृदये प्रदेशे ईश्वरस्य दर्शनं कुर्वन्ति। अन्य श्लोके इदं स्पष्टं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यस्तवैः वेदैः साङ्गक्रमोपनिषदैः गायन्ति यं सामुदा ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो यशान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। देवाय तस्मै नमः। इदम् अस्मिन् श्लोके स्पष्टं ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो। उपरोक्त श्लोके ऋषयः उच्चु ईश्वरस्य ध्यानावस्थायां दर्शनं संभवम्। साररूपेण इदं सिद्धं ध्यानमार्गेण ईश्वरस्य प्राप्तिं संभवं न कोऽपि अन्यमार्गः। मनुष्यस्य प्रथमं धर्मम् आत्मानुसन्धानम् अन्यथा जन्म जन्मान्तरे जन्म मरण चक्रे भ्रमयितुं संभवम्। मनुष्यस्य जन्मना स्वभावः यत् पश्यति बहिर्मुखीं बाह्य जगते ईश्वरस्य अन्वेषयति इदम् असंभवं प्रयासम् अहम् आवाहयामि समस्त मानवम् अंतर्मुखीं भूत्वा स्वान्तः स्थिते ईश्वरस्य अनुसन्धानं कुरु। हे मानव, इयं मनुष्य शरीरं पूर्वजन्म पुण्य कर्म प्रभावेण ईश्वरस्य कृपा प्रसादात् सुलभं भवति। केवलम् अस्मिन् शरीरे ईश्वरस्य दर्शनं संभवम्। अन्य विविध योगिनाम् उदाहरणं संभवम्। अन्य विविध योनिनाम् उदाहरणं पशुयोनिं पक्षिणः योनिं वृक्षं जलचरं नभचरं जीवं थलचरं जीवम् असंभवम् ईश्वर दर्शनम्। केवलं मनुष्य शरीरे ईश्वरस्य दर्शनं संभवम्। अतः हे ईश्वरस्य सर्वश्रेष्ठ निर्माणः मानवः प्रार्थयन्तु ईश्वराः अस्तो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्युर्माम् अमृतं गमय। अतः वार्ता समाप्तः कर्तुम् इच्छामि। भविष्यत्काले वार्तायां ध्यानस्य विविध रूपम् ईश्वरस्य स्वरूपं चर्चां करिष्यामि। मम साग्रह निवेदनं प्रेषयन्तः मम वार्ता मुमुक्षो जनाः ईश्वरोन्मुखाः ईश्वरभक्ताः सत्यान्वेषकाः। अस्य मया कृता वार्ता परमार्थे समर्पिता ईश्वरः सद्गुरुं यस्य इच्छानुसारेण इदं संभवम्। अस्मिन् ईश्वर चर्चायाम् अनेकाः त्रुटिपूर्णाः वाक्यानि प्रयोगम् अभवत्। अहं करजुगलं प्रार्थयामि क्षमस्व मां मुहुर्मुहुः मम भावनां ग्रहणं कुरु न शब्दानुसन्धानं व्याकरण त्रुटिम् अन्वेषणं च क्षमस्व माम् इति। ओम शांति ओम शांति ओम शांति। हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत् अथेति नमामि सद्गुरुम्।